इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः पुनीत त्रिपाठी। आदौ मुख्य वार्ताः। संसदः वित्त संकल्पना पत्र सत्रस्य द्वितीय भागः अद्य पुनः प्रारब्धः। राज्यसभायां रेल संशोधन विधेयके चर्चा जाता। लोकसभायां लेडिंग विधेयकम् अनुमोदितम्। वानुअतु द्वीप राष्ट्रस्य प्रधानमन्त्रिणा ललितमोदिनः पासपोर्ट इति पारपत्रं निरस्तं कर्तुम् आदेशः प्रदत्तः। भारतेन चीन जापान देशाभ्याम् आगतेषु जलोपचर रसायनेषु प्रतिटन मिते $86,900 मितं यावत् एंटी डम्पिंग इति शुल्कम् आरोपितम्। रूसदेशः अद्य द्वौ ब्रिटिश राजनयिकौ गुप्तचर्यायाः आरोपे निष्कासितौ। अपि च महिला प्रीमियर लीग इत्येतस्यां प्रतिस्पर्धायां मुम्बई इंडियन्स दलम् अद्य सायंकाले मुम्बय्यां गुजरात जायंट्स दलं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। लोकसभायाम् अद्य गतवर्षस्य लेंडिंग बिल इति विधेयकं विचाराय अनुमोदनाय च कथितम्। इदं विधेयकं 1985-तमस्य बिल ऑफ लैंडिंग इति भारतीयाधिनियमं प्रतिस्थापयितुं प्रयतते, यत् लैंडिंग बिल इत्यस्य विधेयकस्य निर्गमनार्थं विधि सम्बद्ध संरचना प्रददाति। विधेयकमिदं मालवाहकेन प्रेषकाय प्रदीयमानं पत्रं निर्दिशति। केन्द्रीय मन्त्री सर्बानन्द सोनोवालः सदने विधेयकं प्रस्तुतवान्। वित्त संकल्पना पत्र सत्रस्य द्वितीय चरणस्य प्रथमे दिवसे अद्य संसदः द्वयोः सदनयोः कोलाहलः जातः। तमिलनाडु राज्ये राष्ट्रिय शिक्षा नीतेः कार्यान्वयन विषये शिक्षामन्त्रिणः धर्मेन्द्र प्रधानस्य टिप्पण्यां डीएमके इत्येतस्य तथा च कांग्रेस दलस्य सांसदः विरोध प्रदर्शनं कृतवन्तः। कोलाहलमध्ये सदनं मध्याह्नं 12 यावत् स्थगितम्। प्रश्नकालावधौ डीएमके सांसदेन टी सुमित उतवा थामझाची थंगापंडियन इत्यनेन तमिलनाडु राज्याय धनावंटितस्य विषयः उत्थापितः। मध्याह्न 12 अनन्तरं सदनोपवेशनं पुनः प्रारब्धम्। प्रधानमन्त्री नरेन्द्र मोदी द्विदिवसीय यात्रायै श्वः मॉरिशस देशं सम्प्राप्स्यति। प्रधानमन्त्री मॉरिशस देशस्य राष्ट्रिय दिवसावसरे आयोजयिष्यमाणे समारोहे मुख्यातिथिरूपेण भागं भजिष्यति। प्रधानमन्त्रिणः मोदिनः इयं यात्रा तथा च मार्च मासस्य 12 दिनाङ्के भविष्यमाणाय राष्ट्रिय दिवस समारोहाय सज्जता तीव्रतया प्रचलति। मॉरिशस देशः 68-9 वर्षे ब्रिटिश शासनात् स्वातन्त्र्यं प्राप्नोत्। अस्मिन् देशे प्रतिवर्षे मार्च मासस्य 12 दिनाङ्के राष्ट्रिय दिवसः आमान्यते। 15-2000 प्रधानमन्त्री नरेन्द्र मोदी द्वितीयवारं मॉरिशस देशस्य राष्ट्रिय दिवस समारोहे मुख्यातिथिरूपेण सम्मिलितो भविष्यति। अद्य मॉरिशस देशस्य राजधान्यां पोर्ट लुइस इत्यत्र राष्ट्रिय दिवसावसरे भविष्यमाणाय पथसञ्चलनाय सज्जता प्रचलति। भारतस्यापि एकं दलं मॉरिशस देशस्य राष्ट्रिय दिवस समारोहे भागं ग्रहीष्यति। सहैव भारतीय नौसेनायाः एकः पोतः अपि अस्मिन् अवसरे मॉरिशस देशं प्रति गच्छनस्ति। वानुअतु द्वीप राष्ट्रस्य प्रधानमन्त्रिणा जोथम नापत इत्यनेन नागरिकता योगाय भारतीय प्रीमियर लीग इत्यस्य पूर्व प्रमुखं ललितमोदिनं प्रति निर्गतं वानुअतु पासपोर्ट इति पारपत्रं निरस्तं कर्तुम् आदेशः प्रदत्तः। नापतेन वानुअतु नागरिकतां प्राप्तुं सौभाग्यं न तु अधिकारः इति बोधितम्। दक्षिण प्रशान्त सागरस्य लघुद्वीपराष्ट्रस्य वानुअतु नगरस्य नागरिकतां ललितमोदिना प्राप्तम् इति वार्तावाहिनीषु प्रकाशितानन्तरम् एषः निर्णयः अभवत्। गत शुक्रवासरे विदेश मन्त्रालयेन ललितमोदी लंदन नगरे भारतीयोच्चायोगेन स्वस्य भारतीय पारपत्रं समर्पणार्थम् आवेदनं कृतवान् आसीत्।
विदेश मन्त्रालयस्य प्रवक्त्रा रणधीर जायसवालेन उक्तं यत् विद्यमान नियमानुसारम् अनुरोधस्य समीक्षा भविष्यति। भारतं तस्य विरुद्धं विधि प्रक्रियानुसारं कार्याचरणं करिष्यति इति सः बोधितवान्। ललितमोदी IPL इत्यस्य प्रमुखत्वेन कार्यकाले कोटिरूप्यकाणां भ्रष्टाचारं कृतवान् इत्यस्मिन्नारोपे सः वाञ्छितः अस्ति। सः 10,200 वर्षे भारतं त्यक्त्वा लण्डन नगरे निवसति। प्रियाः श्रोतारः, संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। न्यूजीलैण्ड देशस्य प्रधानमन्त्री क्रिस्टोफर लक्सन इत्येषः अस्य मासस्य 16 दिनाङ्कादारभ्य भारतस्य 5 दिवसीय यात्रायां भविष्यति। तेन सह उच्चस्तरीयः प्रतिनिधिमण्डलोऽपि आगमिष्यति, यस्मिन् मन्त्रिणः, वरिष्ठाधिकारिणः, औद्योगिकनेतारः, वार्ताहराणां प्रतिनिधयः, भारतीय प्रवासी समुदायस्य सदस्याः च सन्ति। विदेशमन्त्रालयेन विज्ञप्तौ उक्तं यत् यात्रावधौ प्रधानमन्त्री लक्सनः प्रधानमन्त्रिणा नरेन्द्रमोदिना सह भारत न्यूजीलैण्ड देशयोः सम्बन्धानां विविधेषु पक्षेषु चर्चां करिष्यति। सः 25,200 दशमः रैसिना संवादस्य उद्घाटनसत्रे मुख्यातिथिरूपेण अपि भागं गृह्णीयात्, मुख्यभाषणं च दद्यात्। श्रीलक्सनः राष्ट्रपति पदासीनया द्रौपदी मुर्मू वर्यया सहापि मेलनं करिष्यति। भारतेन चीन जापान देशाभ्याम् आयातेषु जलोपचारेषु प्रयुक्त रसायनेषु 5 वर्षेभ्यः प्रति टन मिते 86,900 अमेरिकीय डॉलर मितं यावत् एंटी डम्पिंग इति शुल्कम् आरोपितम्। अद्य कम्बोडिया देशस्य सिम रिप नगरे तृतीयः भारत कम्बोडिया विदेश कार्यालय परामर्शः आयोजितः। परामर्शः मैत्रीपूर्ण वातावरणे आयोजितः, यत्र राजनैतिक सहकार्यं, व्यापारः, निवेशश्च, रक्षा सुरक्षा, विकास साहाय्यं, रिक्त संरक्षणं, पुनर्स्थापनं, वाणिज्य दूतावासः, द्विपक्षीय सम्बन्धानां सम्पूर्णपक्षः इत्येतेषां विषयाणां समीक्षायाः अवसरः प्रददाति। केन्द्रीय जलशक्ति मन्त्री CR पाटिलः उक्तवान् यत् जल जीवनोपक्रमस्य कारणेन 80% अधिक ग्रामीण परिवाराः नलिकया जलं प्राप्नुवन्ति। राज्यसभायाम् एकस्य प्रश्नस्य प्रत्युत्तरे श्री पाटिलः उक्तवान् यत् 19,200 वर्षे केवलं 16% ग्रामीण परिवाराणां पार्श्वे नलजलस्य सौविध्यम् आसीत्। इतः प्राक् संसदः बहिः वार्ताहरेण सह वार्तां कुर्वन् केन्द्रीय जलशक्ति मन्त्री CR पाटिलः उक्तवान् यत् गंगानद्याः जलं शुद्धं न तु मलिनम् इति। प्रधानमंत्री नरेंद्र मोदी साहब खुद इतने सालों से पानी पी रहे हैं, हम लोग भी 15-16 सालों से आप लोग भी पानी पी रहे हो। अगर उसमें कुछ गंदा होता है तो अभी तक हम लोग यहाँ बात करने के लिए के सामने नहीं होते। तो ये गलतफहमी पैदा करने की जो कोशिश है उससे सभी लोगों को बचना चाहिए, मगर ऐसे गलतफहमी से आधार पर लोगों के मन में एक डर का माहौल पैदा नहीं करना चाहिए। रूस देशः अद्य 2 ब्रिटिश राजनयिकौ गुप्तचर्यायाः आरोपे सप्ताहद्वयोः आभ्यन्तरे देशात् बहिः गन्तुम् आदेशं दत्तवान्। रूसस्य संघीय सुरक्षा सेवा इत्यनेन कूटनीतिज्ञानाम् उपरि आरोपितं यत् ते मिथ्या निज दत्तांशं प्रदातुं राष्ट्रिय सुरक्षायाः कृते समाह्वानानि जनयितुं कार्याणि कुर्वन्तः आसन्, परञ्च प्रमाणं नास्ति। रूसी विदेश मन्त्रालयेन ब्रिटिश दूतावासस्य एकम् अधिकारिणम् आहूय स्वक्षेत्रे अघोषित ब्रिटिश गुप्तचर पदाधिकारिणः न सहते इति यूक्रेन देशस्य विषये वर्धमानायाः चिन्तायाः मध्ये पूर्वं निष्कासनस्य अनन्तरम् एतत् पदक्षेपः कृतः। महिला प्रीमियर लीग इत्यस्यां क्रिकेट स्पर्धा मालिकायां मुम्बय्याः ब्रेवोर्न क्रीडाङ्गणे मुम्बई इंडियन्स दलं गुजरात जायंट्स दलं सम्मुखीकरिष्यति। क्रीडायाः प्रसारणं 7:30 भविष्यति इति वार्ताः।